कामान् सकलान् अभीष्टान् त्वामाश्रितानां विपन्नराणां श्रयतां प्रयान्ति देवि महास्वाणां रूपैरनेकैर्बहुधात्ममूर्तिं कृताम्बिके तत्प्रकरोति कान्याशास्त्रेषु वेदमीपे श्वाद्येषु वाद्येषु च कात्वदन्या मम त्वकृते महान्धकारे यत्रोगविशाश्चनागा बला यत्र दावानलो यत्र तथाधि मध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरित्वं परिपासि विश्वम् विश्वानिकारधारयसि विश्वम् विश्वेशवन्त्याभवति विश्वाश्रयाय भक्तिनम्राः देवि प्रसीद परिपायलो विधीतेर्नित्यै यथा सर्वदा तदुनैव सद्यः पापानि सर्वजगतां प्रशमन्नयाशु उत्पात पापजनितांश्चमहोपसर्गा प्रणतानां प्रसीदत्वान् देवि विश्वातिहारिणी त्रैलोक्यदास्यनामीते लोकानां